सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। निःस्पृहः गुम्फनदासः। पूर्वं गुम्फनदासः नाम भगवद्भक्तः आसीत्। देवभक्त्या निःस्पृहतया परोपकारिशीलतया च सः सर्वत्र ख्यातः आसीत्। तस्य कीर्तिं श्रुत्वा राजा मानसिंहः तं सत्कर्तुम् इच्छन् स्वयं तदीयं गृहं गतवान्। तदवासरे गुम्फनदासः स्नानं समाप्य पुण्ड्रधारणं कर्तुम् इच्छन् पुत्रीम् आहूय अवदत्, मम आसनं दर्पणं च आनय इति। तदा बालिका हसन्ती अवदत्, ताता, भवतः दर्पणः केनापि पीतः, आसनं च गावा खादितम् इति। एवं तर्हि अन्यत् आसनम् अन्यं दर्पणं च आनय इति पुत्रीम् आदिशत्। गुम्फनदासः पुत्र्या तथैव कृतं। पुण्ड्रं धृत्वा पूजादिकं समाप्य बाहि आगतवान् सः। राजा बाहि स्थित्वा पिता पुत्र्योः सम्भाषणं शृण्वन् आसीत्। महत् आश्चर्यम् अनुभवन् सः बाहिः आगतं गुम्फनदासम् अपृच्छत्, गवा आसनस्य खादनं, केनचित् दर्पणस्य पानं च कथं शक्यम् इति। तदा गुम्फनदासः हसन् उक्तवान्, तृणानि एव मम आसनं, जलमेव मम दर्पणः इति। एतत् श्रुत्वा राजा अवदत्, रजतासनं सुवर्णदर्पणं च अहं कारयित्वा दास्यामि, कृपया स्वीकरणीयं भवता इति। मास्तु तदु भयम् अपि, यतः अमूल्यं वस्तु यावत् भवति तावत् चोरभयम् अपि तिष्ठति इति अवदत् गुम्फनदासः। एवं तर्हि दैनन्दिनव्यवाय धनं स्वीक्रियताम् इति निवेदितवान् राजा। धनं काष्ठकीर्णकीटः इव बाधते, अतः तदपि न आवश्यकम्। अथवा ग्रामाधिकारिपदं स्वीक्रियताम्। किं पदेन? भगवद्भक्तपदं यत् मम अस्ति तेन एव अहं तृप्तः अस्मि। अन्यत् किमपि न आवश्यकम् इति विनयेन अवदत् गुम्फनदासः। तस्य निःस्पृहतां दृष्ट्वा महत् आश्चर्यम् अनुभवन् तं सादरं प्रणम्य ततः गतवान् राजा।